भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अभिनवा पाठावल्याः द्वितीयभागस्य षट्त्रिंशः पाठः। षट्त्रिंशः अकारान्तः पुल्लिङ्गः, षट्त्रिंशः शब्दः प्रथमा विभक्तिः एकवचनं, पाठः अकारान्तः पुल्लिङ्गः, पाठशब्दः प्रथमा विभक्तिः एकवचनं। षट्त्रिंशः विशेषणं, पाठः विशेष्यः। षट्च त्रिंशच्च षट्त्रिंशत्, षट्त्रिंशतां पूरणः षट्त्रिंशः। 36वां पाठ। श्रीः, श्रीः ईकारान्तः स्त्रीलिङ्गः, श्री शब्दः प्रथमा विभक्तिः एकवचनं, श्री। स्वस्ति, स्वस्ति अव्ययः, क्षेम। मुम्बापुर्याः सदा विनीतः पितृभक्तिपरः विश्वनाथः पुण्यपत्तनस्थान् सकलगुणालङ्कृतान् पूज्यतात चरणान् सबहुमानं साष्टाङ्गं प्रणम्य बद्धाञ्जलिर्विज्ञापयति। मुम्बापुर्याः ईकारान्तः स्त्रीलिङ्गः, मुम्बापुरी शब्दः पंचमी विभक्तिः एकवचनं, सदा अव्ययः। विनीतः अकारान्तः पुल्लिङ्गः, विनीतशब्दः प्रथमा विभक्तिः एकवचनं, पितृभक्तिपरः अकारान्तः पुल्लिङ्गः, पितृभक्तिपरशब्दः प्रथमा विभक्तिः एकवचनं। विश्वनाथः अकारान्तः पुल्लिङ्गः, विश्वनाथशब्दः प्रथमा विभक्तिः एकवचनं। पुण्यपत्तनस्थान् अकारान्तः पुल्लिङ्गः, पुण्यपत्तनस्थशब्दः द्वितीया विभक्तिः बहुवचनं। सकलगुणालङ्कृतान् अकारान्तः पुल्लिङ्गः, सकलगुणालङ्कृतशब्दः द्वितीया विभक्तिः बहुवचनं। पूज्यतात चरणान् अकारान्तः पुल्लिङ्गः, पूज्यतात चरणशब्दः द्वितीया विभक्तिः बहुवचनं। सबहुमानम् अव्ययः, साष्टाङ्गम् अव्ययः, प्रणम्य अव्ययः। बद्धाञ्जलिः इकारान्तः पुल्लिङ्गः, बद्धाञ्जलिशब्दः प्रथमा विभक्तिः एकवचनं। विज्ञापयति विपूर्वक ज्ञापि धातुः लट्लकार प्रथमपुरुषः एकवचनं। विनीतः पितृभक्तिपरः, बद्धाञ्जलिः विशेषणानि, विश्वनाथः विशेष्यः। पुण्यपत्तनस्थान् सकलगुणालङ्कृतान् विशेषणे पूज्यतात चरणान् विशेष्यः। मुम्बा च सा पुरी च, मुम्बापुरी तस्याः मुम्बापुर्याः। पितुः भक्तिः पितृभक्तिः, पितृभक्तिः एव परं यस्य सः पितृभक्तिपरः। विश्वस्य नाथः विश्वनाथः। पुण्यस्य पत्तनं पुण्यपत्तनं, पुण्यपत्तने तिष्ठति इति पुण्यपत्तनस्थः, तान् पुण्यपत्तनस्थान्। सकलैः गुणैः अलङ्कृतः, सकलगुणालङ्कृतः, तान् सकलगुणालङ्कृतान्। पूज्यश्चासौ तातश्च, पूज्यतातः, पूज्यतातस्य चरणाः, पूज्यतातचरणाः, तान् पूज्यतातचरणान्। बहुमानेन सह सबहुमानम्। अष्टानाम् अङ्गानां समाहारः अष्टाङ्गम्, अष्टाङ्गैः सह साष्टाङ्गम्। बद्धा अंजलिर्यस्य सह बद्धांजलिः। मुम्बापुरी से सदा विनीत पितृभक्त पर विश्वनाथ, पुण्यपत्तन में स्थित सकल गुणों से अलंकृत पूज्य पिताजी को सम्मान सहित साष्टांग प्रणाम करके हाथ जोड़कर विज्ञापित करता है। कुशलम मम भवताम आशीर्वचनेन। कुशलम अकारान्तः नपुंसकलिंग कुशल शब्दः प्रथमा विभक्तिः एकवचनं, मम सर्वनाम अस्मत् शब्दः षष्ठी विभक्तिः एकवचनं। भवतां तकारान्तः पुल्लिङ्गः, भवत् शब्दः षष्ठी विभक्तिः बहुवचनं। आशीर्वचनेन अकारान्तः नपुंसकलिंग आशीर्वचन शब्दः तृतीया विभक्तिः एकवचनं। आशीषः वचनम आशीर्वचनम, तेन आशीर्वचनेन। आपके आशीर्वचन से मेरा कुशल है। उपदेशामृतैः परिपूर्णं भवतां कृपापत्रं निपीतं लोचनैरश्रुपूर्णैर्मया निहितं च हृदये। उपदेशामृतैः अकारान्तः नपुंसकलिंग उपदेशामृत शब्दः तृतीया विभक्तिः बहुवचनं। परिपूर्णम् अकारान्तः नपुंसकलिंग परिपूर्ण शब्दः प्रथमा विभक्तिः एकवचनं। भवतां तकारान्तः पुल्लिङ्गः भवत् शब्दः षष्ठी विभक्तिः बहुवचनं।
कृपापत्रम् अकारान्तः नपुंसकलिङ्ग कृपापत्रशब्दः प्रथमा विभक्तिः एकवचनं निपीतम् अकारान्तः नपुंसकलिङ्ग निपीतशब्दः प्रथमा विभक्तिः एकवचनं लोचनैः अकारान्तः नपुंसकलिङ्ग लोचनशब्दः तृतीया विभक्तिः एकवचनं अश्रुपूर्णैः अकारान्तः नपुंसकलिङ्ग अश्रुपूर्णशब्दः तृतीया विभक्तिः बहुवचनं मया सर्वनाम अस्मत् शब्दः तृतीया विभक्तिः एकवचनं निहितम् अकारान्तः नपुंसकलिङ्ग निहितशब्दः प्रथमा विभक्तिः एकवचनं च अव्ययः हृदये अकारान्तः नपुंसकलिङ्ग हृदयशब्दः सप्तमी विभक्तिः एकवचनं परिपूर्णं विशेषणं कृपापत्रं विशेष्यः निपीतं विशेषणम् अश्रुपूर्णैः विशेषणं लोचनैः विशेष्यः उपदेशामृतों से भरा हुआ आपका कृपापत्र मेरे द्वारा पढ़ लिया गया है और आंसुओं से भरे आँखों से हृदय में धारण कर लिया गया है। न कदापि विस्मरामि तातवचनं धर्माज्ञां वा न अव्ययः कदा अव्ययः अपि अव्ययः विस्मरामि विपूर्वक स्मृ आध्याने धातुः लट् लकार उत्तमपुरुषः एकवचनं तातवचनम् अकारान्तः नपुंसकलिङ्ग तातवचनशब्दः द्वितीया विभक्तिः एकवचनं धर्माज्ञाम् आकारान्तः स्त्रीलिङ्गः धर्माज्ञा शब्दः द्वितीया विभक्तिः एकवचनं वा अव्ययः तातस्य वचनं तातवचनं तत् तातवचनं धर्मस्य आज्ञा धर्माज्ञा तां धर्माज्ञां पिताजी के वचन को और धर्माज्ञा को कभी नहीं भूलता हूँ। सर्वथा तदनुरोधेनैव वर्तते मे दिनचर्या सर्वथा अव्ययः तदनुरोधेन अकारान्तः पुल्लिङ्गः तदनुरोधशब्दः तृतीया विभक्तिः एकवचनम् एव अव्ययः वर्तते ऋतुवर्तने धातुः लट् लकार प्रथमपुरुषः एकवचनं मे सर्वनाम अस्मत् शब्दः षष्ठी विभक्तिः एकवचनं दिनचर्या आकारान्तः स्त्रीलिङ्गः दिनचर्या शब्दः प्रथमा विभक्तिः एकवचनं तस्य अनुरोधः तदनुरोधः तेन तदनुरोधेन दिनेचर्या दिनचर्या मेरी दिनचर्या नितांत उसी के अनुरूप है। अतीते रविवासरे गतवन्तो वयं कतिचित् सहाध्यायिनः समीपस्थं घारापुरी नाम द्वीपं द्रष्टुम् अतीते अकारान्तः पुल्लिङ्गः अतीतशब्दः सप्तमी विभक्तिः एकवचनं रविवासरे अकारान्तः पुल्लिङ्गः रविवासरशब्दः सप्तमी विभक्तिः एकवचनं गतवन्तः तकारान्तः पुल्लिङ्गः गतवत् शब्दः प्रथमा विभक्तिः बहुवचनं वयं सर्वनाम पुल्लिङ्ग अस्मत् शब्दः प्रथमा विभक्तिः बहुवचनं कतिचित् अव्ययः सहाध्यायिनः नकारान्तः पुल्लिङ्गः सहाध्यायिन् शब्दः प्रथमा विभक्तिः बहुवचनं समीपस्थम् अकारान्तः पुल्लिङ्गः समीपस्थशब्दः द्वितीया विभक्तिः एकवचनं घारापुरी ईकारान्तः स्त्रीलिङ्गः घारापुरी शब्दः प्रथमा विभक्तिः एकवचनं नाम अव्ययः द्वीपम् अकारान्तः पुल्लिङ्गः द्वीपशब्दः द्वितीया विभक्तिः एकवचनं द्रष्टुम् अव्ययः अतीते विशेषणं रविवासरे विशेष्यः समीपस्थं विशेषणं द्वीपं विशेष्यः कतिचित् विशेषणं सहाध्यायिनः विशेष्यः सः अधीयते इति सहाध्यायिनः समीपे तिष्ठति इति समीपस्थः तं समीपस्थं बीते रविवार हम सब कुछ सहपाठी समीप में स्थित घारापुरी नाम के द्वीप को देखने के लिए गए। सुप्रभाते अग्निपोतं समारुह्य प्रस्थिता वयं घटिकाद्वयेनैव तत्र प्राप्ताः। सुप्रभाते अकारान्तः पुल्लिङ्गः सुप्रभातशब्दः सप्तमी विभक्तिः एकवचनम् अग्निपोतम् अकारान्तः पुल्लिङ्गः अग्निपोतशब्दः द्वितीया विभक्तिः एकवचनं समारुह्य अव्ययः प्रस्थिताः अकारान्तः पुल्लिङ्गः प्रस्थितशब्दः प्रथमा विभक्तिः बहुवचनं वयं सर्वनाम अस्मत् शब्दः प्रथमा विभक्तिः बहुवचनं घटिकाद्वयेन अकारान्तः नपुंसकलिङ्ग घटिकाद्वये शब्दः तृतीया विभक्तिः एकवचनम् एव अव्ययः तत्र अव्ययः प्राप्ताः
अकारान्तः पुल्लिङ्गः प्राप्तशब्दः प्रथमा विभक्तिः बहुवचनम्। अग्नेः पोतः अग्निपोतः तम् अग्निपोतम्। घटिकयोः द्वयं घटिकाद्वयं तेन घटिकाद्वयेन। प्रातःकाल अग्निपोत पर चढ़कर प्रस्थान किए हम सब 2 घंटे में ही वहाँ पहुँच गए। वृक्षैस्तृणैश्चावृतं तत्स्थानं विद्यते। वृक्षैः अकारान्तः पुल्लिङ्गः वृक्षशब्दः तृतीया विभक्तिः बहुवचनं तृणैः। अकारान्तः नपुंसकलिङ्ग तृणशब्दः तृतीया विभक्तिः बहुवचनं च अव्ययः आवृतम्। अकारान्तः नपुंसकलिङ्ग आवृतशब्दः प्रथमा विभक्तिः एकवचनं तत् सर्वनाम नपुंसकलिङ्ग तत् शब्दः प्रथमा विभक्तिः एकवचनं स्थानम् अकारान्तः नपुंसकलिङ्ग स्थानशब्दः प्रथमा विभक्तिः एकवचनं विद्यते विदसत्तायां धातुः लट्लकार प्रथमपुरुषः एकवचनम्। आवृतं विशेषणं तत् विशेषणं स्थानं विशेष्यः। वह स्थान वृक्षों से और घासों से ढका हुआ है। वन्यैः पशुभिस्तत्र भाव्यमिति मे निश्चयः। वन्यैः अकारान्तः पुल्लिङ्गः वन्यशब्दः तृतीया विभक्तिः बहुवचनं पशुभिः। उकारान्तः पुल्लिङ्गः पशुशब्दः तृतीया विभक्तिः बहुवचनं तत्र अव्ययः भाव्यम्। अकारान्तः नपुंसकलिङ्ग भाव्यशब्दः प्रथमा विभक्तिः एकवचनम् इति अव्ययः। मे सर्वनाम अस्मत् शब्दः षष्ठी विभक्तिः एकवचनं निश्चयः। अकारान्तः पुल्लिङ्गः निश्चय शब्दः प्रथमा विभक्तिः एकवचनं। वन्यैः विशेषणं पशुभिः विशेष्यः। वहाँ पर वन्य पशु होने चाहिए ऐसा मेरा निश्चय है। किंतु नैकोपि दृष्टिपथम आगतोऽस्माकं। किंतु अव्ययः न अव्ययः एकः सर्वनाम पुल्लिङ्ग एकशब्दः प्रथमा विभक्तिः एकवचनम् अपि अव्ययः दृष्टिपथम्। अकारान्तः पुल्लिङ्गः दृष्टिपथशब्दः द्वितीया विभक्तिः एकवचनम् आगतः। अकारान्तः पुल्लिङ्गः आगतशब्दः प्रथमा विभक्तिः एकवचनम्। अस्माकं सर्वनाम अस्मत् शब्दः षष्ठी विभक्तिः बहुवचनम्। दृष्टेः पंथाः दृष्टिपथः तम दृष्टिपथम्। किंतु हमारे दृष्टि में एक भी नहीं आया। द्वीपस्य मध्यदेशमुन्नतमधिरुह्य प्रापद्यामहि पाण्डवैरुत्कीर्णं गह्वरम्। द्वीपस्य अकारान्तः पुल्लिङ्गः द्वीपशब्दः षष्ठी विभक्तिः एकवचनं। मध्यदेशम् अकारान्तः पुल्लिङ्गः मध्यदेशशब्दः द्वितीया विभक्तिः एकवचनम्। उन्नतम् अकारान्तः पुल्लिङ्गः उन्नतशब्दः द्वितीया विभक्तिः एकवचनम्। अधिरुह्य अव्ययः प्रापद्यामहि प्रपूर्वक पदगतौ धातुः लङ्लकार उत्तमपुरुषः बहुवचनं। पाण्डवैः अकारान्तः पुल्लिङ्गः पाण्डवशब्दः तृतीया विभक्तिः बहुवचनम्। उत्कीर्णम् अकारान्तः नपुंसकलिङ्ग उत्कीर्णशब्दः द्वितीया विभक्तिः एकवचनं। गह्वरम् अकारान्तः नपुंसकलिङ्ग गह्वरशब्दः द्वितीया विभक्तिः एकवचनम्। उन्नतं विशेषणं मध्यदेशं विशेष्यः। उत्कीर्णं विशेषणं गह्वरं विशेष्यः। मध्यश्चासो देशश्च मध्यदेशः तम मध्यदेशम्। द्वीप के ऊंचे मध्यदेश पर चढ़कर पांडवों के द्वारा खोदे गए गुहा पर पहुँचे। अहो विशाला सा गुहा। अहो अव्ययः विशाला आकारान्तः स्त्रीलिङ्गः विशाला शब्दः प्रथमा विभक्तिः एकवचनं। सा सर्वनाम स्त्रीलिङ्ग तत् शब्दः प्रथमा विभक्तिः एकवचनं। गुहा आकारान्तः स्त्रीलिङ्गः गुहा शब्दः प्रथमा विभक्तिः एकवचनं। विशाला सा विशेषणे गुहा विशेष्यः। ओहो वह गुहा विशाल है। न जाने कति वर्षाणि यतमानैः पाण्डवैः तक्षितं तद्विवरम्। न अव्ययः जाने ज्ञा अवबोधने धातुः लट्लकार उत्तमपुरुषः एकवचनं। कति नपुंसकलिङ्ग कति शब्दः द्वितीया विभक्तिः बहुवचनं। वर्षाणि अकारान्तः नपुंसकलिङ्ग वर्षशब्दः द्वितीया विभक्तिः बहुवचनं। यतमानैः अकारान्तः पुल्लिङ्गः यतमानशब्दः तृतीया विभक्तिः बहुवचनं। पाण्डवैः अकारान्तः पुल्लिङ्गः पाण्डवशब्दः तृतीया विभक्तिः बहुवचनं। तक्षितम् अकारान्तः नपुंसकलिङ्ग तक्षितशब्दः प्रथमा विभक्तिः एकवचनं। तत् सर्वनाम नपुंसकलिङ्ग तत् शब्दः प्रथमा विभक्तिः एकवचनं।
विवरम अकारान्तः नपुंसकलिंग विवर शब्दः प्रथमा विभक्तिः एकवचनम्। कति विशेषणं वर्षाणि विशेष्यः यतमानैः विशेषणं पाण्डवैः विशेष्यः तक्षितं तत् विशेषणे विवरं विशेष्यः। न जाने प्रयत्न करते हुए पांडवों के द्वारा वह गुफा कितने वर्षों में खोदा गया है। परम तत्रस्था जनाः कथयन्ति यद एकस्यामेव रात्र्यां तदुत्खातं तैर्महापुरुषैरिति। परम अव्ययः तत्रस्थाः अकारान्तः पुल्लिङ्गः तत्रस्थ शब्दः प्रथमा विभक्तिः बहुवचनं जनाः अकारान्तः पुल्लिङ्गः जनशब्दः प्रथमा विभक्तिः बहुवचनं कथयन्ति कथवाक्यप्रबन्धे धातुः लट्लकार प्रथमपुरुषः बहुवचनं यत् अव्ययः एकस्यां सर्वनाम स्त्रीलिंग एकशब्दः सप्तमी विभक्तिः एकवचनम् एव अव्ययः रात्र्याम् ईकारान्तः स्त्रीलिंगः रात्रि शब्दः सप्तमी विभक्तिः एकवचनं तत् सर्वनाम नपुंसकलिंग तत् शब्दः प्रथमा विभक्तिः एकवचनम् उत्खातम् अकारान्तः नपुंसकलिंग उत्खात शब्दः प्रथमा विभक्तिः एकवचनं तैः सर्वनाम पुल्लिंग तत् शब्दः तृतीया विभक्तिः बहुवचनं महापुरुषैः अकारान्तः पुल्लिंगः महापुरुष शब्दः तृतीया विभक्तिः बहुवचनम् इति अव्ययः। तत्रस्थाः विशेषणं जनाः विशेष्यः एकस्यां विशेषणं रात्र्यां विशेष्यः तत् उत्खातं विशेषणे विवरं विशेष्यः तैः विशेषणं महापुरुषैः विशेष्यः। पर वहाँ के लोग कहते हैं कि उन महापुरुषों के द्वारा एक ही रात्रि में वह खोदा गया। बहवो वीराः साधवो गजा वाजिनश्च भित्तिषु प्रकल्पिताः स्थाने स्थाने दृश्यन्ते। बहवः उकारान्तः पुल्लिङ्गः बहुशब्दः प्रथमा विभक्तिः बहुवचनं वीराः अकारान्तः पुल्लिङ्गः वीरशब्दः प्रथमा विभक्तिः बहुवचनं साधवः उकारान्तः पुल्लिङ्गः साधुशब्दः प्रथमा विभक्तिः बहुवचनं गजाः अकारान्तः पुल्लिङ्गः गजशब्दः प्रथमा विभक्तिः बहुवचनं वाजिनः नकारान्तः पुल्लिङ्गः वाजिनशब्दः प्रथमा विभक्तिः बहुवचनं च अव्ययः भित्तिषु इकारान्तः स्त्रीलिङ्गः भित्तिशब्दः सप्तमी विभक्तिः बहुवचनं प्रकल्पिताः अकारान्तः पुल्लिङ्गः प्रकल्पितशब्दः प्रथमा विभक्तिः बहुवचनं स्थाने अकारान्तः नपुंसकलिङ्गस्थानशब्दः सप्तमी विभक्तिः एकवचनं दृश्यन्ते दृशिर्प्रेक्षणे धातुः लट्लकार प्रथमपुरुषः बहुवचनं। स्थान स्थान पर बहुत सारे वीर साधु हाथी और घोड़े दीवारों पर उकेरे हुए दिखते हैं। विपुला सुरेखाश्च विद्यन्ते सर्वाः प्रतिमाः विपुलाः आकारान्तः स्त्रीलिङ्गः विपुला शब्दः प्रथमा विभक्तिः बहुवचनं सुरेखाः आकारान्तः स्त्रीलिङ्गः सुरेखा शब्दः प्रथमा विभक्तिः बहुवचनं च अव्ययः विद्यन्ते विदसत्तायां धातुः लट्लकार प्रथमपुरुषः बहुवचनं सर्वाः सर्वनाम स्त्रीलिङ्ग सर्वशब्दः प्रथमा विभक्तिः बहुवचनं प्रतिमाः आकारान्तः स्त्रीलिङ्गः प्रतिमा शब्दः प्रथमा विभक्तिः बहुवचनं विपुलाः विशेषणं सुरेखाः विशेष्यः सर्वाः विशेषणं प्रतिमाः विशेष्यः। सारी प्रतिमाएं गहरे रेखा वाले हैं। तासु सर्वासु रम्यतमः बृहत्तमश्च वर्तते अर्धनारी नटेश्वरः। तासु सर्वनाम स्त्रीलिंग तत्शब्दः सप्तमी विभक्तिः बहुवचनं सर्वासु सर्वनाम स्त्रीलिंग सर्वशब्दः सप्तमी विभक्तिः बहुवचनं रम्यतमः अकारान्तः पुल्लिङ्गः रम्यतमशब्दः प्रथमा विभक्तिः एकवचनं बृहत्तमः अकारान्तः पुल्लिङ्गः बृहत्तमशब्दः प्रथमा विभक्तिः एकवचनं च अव्ययः वर्तते वृतुवर्तने धातुः लट्लकार प्रथमपुरुषः एकवचनम् अर्धनारी नटेश्वरः अकारान्तः पुल्लिङ्गः अर्धनारी नटेश्वर शब्दः प्रथमा विभक्तिः एकवचनं रम्यतमः बृहत्तमः विशेषणे अर्धनारी नटेश्वरः विशेष्यः। सर्वे इमे रम्याः अयमेषाम् अतिशयेन रम्यः रम्यतमः। सर्वे इमे बृहन्तः अयमेषाम् अतिशयेन बृहत्तमः। अर्धं नार्याः अर्धनारी
अर्धनारी चासो नटेश्वरश्च, अर्धनारी नटेश्वरः। उन सब में सुंदर और बड़ा अर्धनारी नटेश्वर है। तस्मिन् गह्वरे सन्ति केचित् जलाशयाः, तस्मिन् सर्वनाम नपुंसकलिंग तत्शब्दः सप्तमी विभक्तिः एकवचनं, गह्वरे अकारान्तः नपुंसकलिंग गह्वर शब्दः सप्तमी विभक्तिः एकवचनं, सन्ति असभुवि धातुः लट्लकार प्रथमपुरुषः बहुवचनं, केचित् अव्ययः, जलाशयाः अकारान्तः पुल्लिङ्गः जलाशय शब्दः प्रथमा विभक्तिः बहुवचनं, तस्मिन् विशेषणे गह्वरे विशेष्यः, केचित् विशेषणं जलाशयाः विशेष्यः। उस गुफा में कुछ जलाशय हैं, बहु मधुरम शीतलम निर्मलम च तेषां जलम। बहु अव्ययः मधुरम अकारान्तः नपुंसकलिंग मधुर शब्दः प्रथमा विभक्तिः एकवचनं, शीतलम अकारान्तः नपुंसकलिंग शीतल शब्दः प्रथमा विभक्तिः एकवचनं, निर्मलम अकारान्तः नपुंसकलिंग निर्मल शब्दः प्रथमा विभक्तिः एकवचनं, च अव्ययः तेषां सर्वनाम पुल्लिंग तत्शब्दः षष्ठी विभक्तिः बहुवचनं, जलम अकारान्तः नपुंसकलिंग जल शब्दः प्रथमा विभक्तिः एकवचनं। उनका जल बहुत ही मीठा, ठंडा और निर्मल है। महानसम शय्यागारम सभास्थानम देवालय इति भिन्ना विभागाः स्पष्टं निर्दिष्टा अस्यां गुहायां। महानसम अकारान्तः नपुंसकलिंग महानस शब्दः प्रथमा विभक्तिः एकवचनं, शय्यागारम अकारान्तः नपुंसकलिंग शय्यागार शब्दः प्रथमा विभक्तिः एकवचनं, सभास्थानम अकारान्तः नपुंसकलिंग सभास्थान शब्दः प्रथमा विभक्तिः एकवचनं, देवालयः अकारान्तः पुल्लिङ्गः देवालय शब्दः प्रथमा विभक्तिः एकवचनम्, इति अव्ययः भिन्नाः अकारान्तः पुल्लिङ्गः भिन्न शब्दः प्रथमा विभक्तिः बहुवचनं, विभागाः अकारान्तः पुल्लिङ्गः विभाग शब्दः प्रथमा विभक्तिः बहुवचनं, स्पष्टम् अव्ययः निर्दिष्टाः अकारान्तः पुल्लिङ्गः निर्दिष्ट शब्दः प्रथमा विभक्तिः बहुवचनम्, अस्यां सर्वनाम स्त्रीलिंग इदं शब्दः सप्तमी विभक्तिः एकवचनं, गुहायाम् आकारान्तः स्त्रीलिंगः गुहा शब्दः सप्तमी विभक्तिः एकवचनम्, अस्यां विशेषणं गुहायां विशेष्यः, भिन्नाः विशेषणं विभागाः विशेष्यः। इस गुफा में पाकशाला, शयन कक्ष, सभास्थान, देवालय ऐसे भिन्न भिन्न विभाग स्पष्ट निर्दिष्ट हैं। भारतीय शिल्पकलायाः पुरातनी प्रतिमेषा कुतूहलं जनयति प्रेक्षकाणां हृदये। भारतीय शिल्पकलायाः आकारान्तः स्त्रीलिंगः भारतीय शिल्पकला शब्दः षष्ठी विभक्तिः एकवचनं, पुरातनी ईकारान्तः स्त्रीलिंगः पुरातनी शब्दः प्रथमा विभक्तिः एकवचनं, प्रतिमा आकारान्तः स्त्रीलिंगः प्रतिमा शब्दः प्रथमा विभक्तिः एकवचनम्, एषा सर्वनाम स्त्रीलिंग एतत् शब्दः प्रथमा विभक्तिः एकवचनं, कुतूहलम् अकारान्तः नपुंसकलिंग कुतूहल शब्दः द्वितीया विभक्तिः एकवचनं, जनयति जने प्रादुर्भावे धातुः लट् लकार प्रथमपुरुषः एकवचनं, प्रेक्षकाणाम् अकारान्तः पुल्लिङ्गः प्रेक्षक शब्दः षष्ठी विभक्तिः बहुवचनं, हृदये अकारान्तः नपुंसकलिंग हृदय शब्दः सप्तमी विभक्तिः एकवचनं, पुरातनी एषा विशेषणे प्रतिमा विशेष्यः। भारतीयानां शिल्पकला भारतीय शिल्पकला तस्याः भारतीय शिल्पकलायाः। भारतीय शिल्पकला का यह प्राचीन प्रतिमा दर्शकों के हृदय में कुतूहलता को उत्पन्न करता है। कथम एतादृशो निवासः शक्य आसीत् तस्मिन् काले। कथम अव्ययः एतादृशः अकारान्तः पुल्लिङ्गः एतादृश शब्दः प्रथमा विभक्तिः एकवचनं, निवासः अकारान्तः पुल्लिङ्गः निवास शब्दः प्रथमा विभक्तिः एकवचनं, शक्यः अकारान्तः पुल्लिङ्गः शक्य शब्दः प्रथमा विभक्तिः एकवचनम्, आसीत् असभुवि धातुः लङ्लकार प्रथमपुरुषः एकवचनं, तस्मिन् सर्वनाम पुल्लिङ्ग तत्शब्दः सप्तमी विभक्तिः एकवचनं, काले अकारान्तः पुल्लिङ्गः कालशब्दः सप्तमी विभक्तिः एकवचनम्, एतादृशः विशेषणं निवासः विशेष्यः, तस्मिन् विशेषणं काले विशेष्यः।
उस समय कैसे इस प्रकार का निवास संभव था? रणधीरा अपि शिल्पकारा अभवन्। रणधीराः अकारान्तः पुल्लिङ्गः, रणधीरशब्दः प्रथमा विभक्तिः बहुवचनम्, अपि अव्ययः शिल्पकाराः अकारान्तः पुल्लिङ्गः, शिल्पकारशब्दः प्रथमा विभक्तिः बहुवचनम्, अभवन् भूसत्तायां धातुः लट्लकार प्रथमपुरुषः लङ्लकार प्रथमपुरुषः बहुवचनम्। वीर योद्धा भी शिल्पकार हुए। इति विविधा विचारा उदभवन् अस्माकं चेतसि। इति अव्ययः विविधाः अकारान्तः पुल्लिङ्गः विविधशब्दः प्रथमा विभक्तिः बहुवचनं, विचाराः अकारान्तः पुल्लिङ्गः विचारशब्दः प्रथमा विभक्तिः बहुवचनम्, उदभवन् उत्पूर्वक भूसत्तायां धातुः लङ्लकार प्रथमपुरुषः बहुवचनम्, अस्माकं सर्वनाम अस्मत् शब्दः षष्ठी विभक्तिः बहुवचनं, चेतसि सकारान्तः नपुंसकलिङ्ग चेतस् शब्दः सप्तमी विभक्तिः एकवचनम्। विविधाः विशेषणं, विचाराः विशेष्यः। ऐसे नाना प्रकार के विचार हमारे मन में उत्पन्न हुए। परस्परैः सह संलापं कुर्वन्तो वयं तत्रैव अभुञ्ज्महि विश्रान्तिं चान्वभवाम। परस्परैः अकारान्तः पुल्लिङ्गः परस्परशब्दः तृतीया विभक्तिः बहुवचनं, सह अव्ययः संलापम् अकारान्तः पुल्लिङ्गः संलापशब्दः द्वितीया विभक्तिः एकवचनं, कुर्वन्तः तकारान्तः पुल्लिङ्गः कुर्वत् शब्दः प्रथमा विभक्तिः बहुवचनं, वयं सर्वनाम अस्मत् शब्दः प्रथमा विभक्तिः बहुवचनं, तत्र अव्ययः एव अव्ययः अभुञ्ज्महि भुजपालनाभ्यवहारयोः धातुः लङ्लकार उत्तमपुरुषः बहुवचनं, विश्रान्तिम् इकारान्तः स्त्रीलिङ्गः विश्रान्तिशब्दः द्वितीया विभक्तिः एकवचनं, च अव्ययः अन्वभवाम अनुपूर्वक भूसत्तायां धातुः लङ्लकार उत्तमपुरुषः बहुवचनं। परस्पर वार्तालाप करते हुए हम सब वहीं खाए और विश्रांति का अनुभव किए। सायं पुनरग्निपोतम् आरुह्य निवृत्ता वयं क्षेमेन मुम्बापुरीम्। सायं अव्ययः पुनः अव्ययः अग्निपोतम् अकारान्तः पुल्लिङ्गः अग्निपोतशब्दः द्वितीया विभक्तिः एकवचनम्, आरुह्य अव्ययः निवृत्ताः अकारान्तः पुल्लिङ्गः निवृत्तशब्दः प्रथमा विभक्तिः बहुवचनं, वयं सर्वनाम अस्मत् शब्दः प्रथमा विभक्तिः बहुवचनं, क्षेमेण अकारान्तः नपुंसकलिङ्ग क्षेमशब्दः तृतीया विभक्तिः एकवचनं, मुम्बापुरीम् ईकारान्तः स्त्रीलिङ्गः मुम्बापुरी शब्दः द्वितीया विभक्तिः एकवचनं। फिर सायंकाल अग्निपोत पर चढ़कर हम सब सकुशल मुम्बापुरी लौटे। इत्येतादृशः प्रथमः जलप्रवासः अङ्गीकृतो मया। इति अव्ययः एतादृशः अकारान्तः पुल्लिङ्गः एतादृशशब्दः प्रथमा विभक्तिः एकवचनं, प्रथमः अकारान्तः पुल्लिङ्गः प्रथमशब्दः प्रथमा विभक्तिः एकवचनं, जलप्रवासः अकारान्तः पुल्लिङ्गः जलप्रवासशब्दः प्रथमा विभक्तिः एकवचनम्, अङ्गीकृतः अकारान्तः पुल्लिङ्गः अङ्गीकृतशब्दः प्रथमा विभक्तिः एकवचनं, मया सर्वनाम अस्मत् शब्दः तृतीया विभक्तिः एकवचनम्। एतादृशः प्रथमः विशेषणे जलप्रवासः विशेष्यः, अङ्गीकृतः विशेषणम्। जले प्रवासः जलप्रवासः। ऐसे इस प्रकार का पहला जल प्रवास मेरे द्वारा किया गया। मातृभ्यो मदीयः प्रणामो वाच्यः। मातृभ्यः ऋकारान्तः स्त्रीलिङ्गः मातृशब्दः चतुर्थी विभक्तिः बहुवचनं, मदीयः अकारान्तः पुल्लिङ्गः मदीयशब्दः प्रथमा विभक्तिः एकवचनं, प्रणामः अकारान्तः पुल्लिङ्गः प्रणामशब्दः प्रथमा विभक्तिः एकवचनं, वाच्यः अकारान्तः पुल्लिङ्गः वाच्यशब्दः प्रथमा विभक्तिः एकवचनं, मदीयः विशेषणं प्रणामः विशेष्यः। माता को मेरा प्रणाम कहना। अनुजेभ्यश्च सस्नेहं ममाशीर्वादः। अनुजेभ्यः अकारान्तः पुल्लिङ्गः अनुजशब्दः चतुर्थी विभक्तिः बहुवचनं, च अव्ययः सस्नेहम् अव्ययः, मम सर्वनाम अस्मत् शब्दः षष्ठी विभक्तिः एकवचनम्, आशीर्वादः अकारान्तः पुल्लिङ्गः आशीर्वादशब्दः प्रथमा विभक्तिः एकवचनं। स्नेहेन सह सस्नेहम्। आशिषः वादः आशीर्वादः।
और अनुजों को मेरा सस्नेह आशीर्वाद। सदाज्ञा विधायी तात चरणानुरक्तः। सदा अव्ययः आज्ञा विधायी नकारान्तः पुल्लिंगः आज्ञा विधायिन् शब्दः प्रथमा विभक्तिः एकवचनं। तात चरणानुरक्तः अकारान्तः पुल्लिंगः तात चरणानुरक्त शब्दः प्रथमा विभक्तिः एकवचनम्। आज्ञां विधातुं शीलम् अस्य इति आज्ञा विधायी। तात चरणेषु अनुरक्तः तात चरणानुरक्तः। सदा आज्ञा का पालन करने वाला तात चरणों में अनुरक्त। जोशी कुलोत्पन्नः विश्वनाथः। जोशी कुलोत्पन्नः अकारान्तः पुल्लिंगः जोशी कुलोत्पन्न शब्दः प्रथमा विभक्तिः एकवचनं। विश्वनाथः अकारान्तः पुल्लिंगः विश्वनाथ शब्दः प्रथमा विभक्तिः एकवचनं। जोशी कुलोत्पन्नः विशेषणं विश्वनाथः विशेष्यः। जोशी कुले उत्पन्नः जोशी कुलोत्पन्नः। जोशी कुल में उत्पन्न विश्वनाथ इति षट्त्रिंशः पाठः।